श्रीगणेशाय नमः। श्रीवेदपुरुषाय नमः। अथ रुद्राष्टाध्यायी पाठः। षडङ्गन्यासाः। हरिः ॐ मनो ज्योतिर्जुषदां यस्य बृहस्पतिर्जज्ञामिमन् तनो त्वरिष्टं जज्ञगुंसमिमं दधातु विश्वे देवास इह मादयन्तामों प्रतिष्ठ। ॐ हृदयाय नमः। ॐ अवोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखाशं जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रते नाकमच्छ। ॐ शीर्षे स्वाहा। ॐ मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुंसं राजमतिथिं जनानामासन्न पात्रै जनयन्त देवाः। ॐ शिखायै वषट्। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुभ्यां धमति सम्पत्त्रैर्द्यावा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वषट्। ॐ मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधेरिह विखमन्तः सदमित्वा हवामहे अस्त्राय फट्। ध्याये नित्यं महेशं रजतगिरिनिभां चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। अथ प्रथमोऽध्यायः। श्रीगणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वशो मम आहमजानि गर्भधामा त्वमजासि गर्भधाम गायत्री त्रिष्टुप् जगत्यानुष्टुप् पङ्क्त्याशः बृहत्युष्णिः ककुपशोचिभिः सम्यन्तु त्वा द्विपदाश्चाश्चतुपदास्त्रिपदाश्च खड्पदाः विछन्दाश्च षच्छन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वेखां पन्था मनोदृश्यधीरा अन्वालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुषुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपशो मनीखिणो यज्ञे कृणवन्ति विदथे खुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविखत्परिगृहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुङ्गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वा निवजन्मनुख्यान्ने नीयते भीषुभ्रवाजिन इव प्रतिष्ठां जदजिरैज्वविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपातौ सभूमिगुं सर्वात् श्रुत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः
पुरुषः पादोषेहा भवत् पुनः ततो विह्वन्वक्रामत्सासनान शने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादिज्ञात् सर्वाहुतः संभृतं प्रेघदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मादिज्ञात् सर्वाहुतारिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादश्वा अजायन्त जे केचोभयादतः गावो ह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः क्षिप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे जत्पुरुषं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकान् अकल्पयन् जत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीद्दाज्यङ्ग्रीक्मैध्मः शरद्धविः सप्तास्यासन् परिधय स्त्रिः सप्तसमिधः कृताः देवा यज्ञन्तन्वाना अवदनन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्न ते हनाकं महिमानः सचन्त तत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्यः आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मणे रुचं ब्राह्म्यै जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वैवं ब्रह्मणो विद्या तस्य देवा अशन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातं कृष्णन्निखाणामम्म इखाण सर्वलोकम् इखाण हरिः ॐ आशुः शिशानो वृषभो न भीमो घना घनः क्षोभणश्च रेखणीनां शङ्कन्दनो निमिष एकवीरः शतगुंसेना अजयः साकमिन्द्रः शङ्कन्दनेन निमिषेण जिष्णुना जुत्कारेण दुश्चवनेन धिष्णुना तदिन्द्रेण जयत तसहध्वं जुधो नरैकुहस्तेन विष्णा शैकुहस्तैः सौनिखं कृभिवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजि सोमपाबाहु सदुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रान् अपवाधमानः प्रभञ्जनस्सेनाः प्रवीणोज्जुधाजयन्नस्माकमेध्यविदा रथानां बलविज्ञायस्थविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं वज्रवाहुं जयन्तमज्म प्रमीणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुश्यवनः प्रतनाखाडजिध्योऽस्माकगुंसेन अवतु प्रयुस्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णौ वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्धग्रह्म महामनसां भुवनच्यवानाङ्घोखो देवानां जयतामुदस्थात उद्धरेखयमघवन्नान्युधान्युसत्त्वानां मामकानां मनागुंसि
उद्वृत्रहन्वाजिनां वाजिनानुद्रधानां जयतां जन्तुघोखाः अस्माकमिन्द्रः समृते खुद्वाजे ख्वस्माकं जायिकवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मान् उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेः अभिप्रेः निर्दयर्सुशोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापदशरव्ये ब्रह्म सघुंसिते गच्छामित्रान् प्रपद्य स्वमामीखां कञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रा वः सन्तु बाहवो नाधृक्या यथा शत अशौजासेना मरुतः परेखामभ्यैति न ओजसा स्प्रदमाना ताङ्गुहत तमसा पौरतेन यथामि अन्यो अन्यन्न जानन्न जत्रवाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाः शर्म गच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्तम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ मा बिभ्राट् बृहत्पिबतु सौम्यं मध्वायुर्दोधद्यज्ञोपतावविहृतं वादजूतो जो अभिरक्षत्मना प्रजाः पुपोख पुरुधा विराजति उदुत्यं यादवेदशं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरण्यन्तञ्जनान् अनु त्वं वरुण पश्यसि दैव्यावध्वर्जुवागतगुं रथेन सूर्यत्वचा मध्वाजज्ञगुं समञ्जाथे तं प्रज्ञथा यं वेन शित्रं देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठता तिम्बरहि खदगुं सर्विदं प्रतीचीनं वृजनन्दो हसे धुनिमाशुं जयन्तमनुयासु वर्धसे अयं वेनश्चोदयत् प्रश्नेगर्भात् ज्योतिर्जरायुरजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विभ्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुखश्च आन इडाभ्रिविदथे सुषस्ति विश्वान्नरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिवित्वे मणिखा ज्योतिद्यागच्छ वृत्राहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वसे तरणि विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततगुं सञ्जभार जदेदयुक्तः हरितः सदस्थादाद्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृषदस्य वाजः कृष्णमन्यधरितः सम्भरन्ति बडमहान् असि सूर्यबडादित्यमहान् असि महस्ते सतो महिमापनस्य तेधा देव महान् असि बट्सूर्यस्रवसा महान् असि सत्रादेव महान् असि मह्नादेवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेन्द्रिन्द्रस्य वक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अद्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेना देवो जाति भुवनानि पश्यन् हरिः ॐ मा ॐ भुः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतो दैखवे नमः बाहुभ्याम् उतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ताभिचाकसेः जामिखुङ्गिरिशन्तहस्ते बिभर्गस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुखं जगद शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना अशत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखको अहिश्च सर्वाञ्जं भयन्त सर्वांश्च जातु धान्यो धराचीः पराशुव असौजस्ताम्रो अरुणौ तपभ्रुः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुताः सहस्रशो वैखा गुं हेड ईमहि असौजो वसर्वति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदाहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयो रात्न्योर्जाम्मजाश्च ते हस्तैखवः पराता भगवोऽपविज्यन् धनुः कप्रतिनो विशल्यो बाणवान् उत अनेशन्नस्य जाइखवा भूरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तोमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् नृणक्तु
विश्वदः अथो जयखुदिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्वगुं सहस्राक्षसते खुदे निशीर्जशल्यानां मुखा शिवो नः शोभना भव नमस्तायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधेरिह विह्वन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय त्विखीमते पथीनां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हित्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिनाव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणै हुधिमते तस्कराणां पतये नमो नमः श्रीकायुभ्यो जिघागुंशद्भ्यो विष्णदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो कृन्तानां पतये नमः नमः उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वायुभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो शद्भ्यश्च वो नमो नमो विसृजद्भ्यो प्रतिदद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो सपतिभ्यश्च वो नमो नमः आभ्याधिनीभ्यो विविधन्तिभ्यश्च वो नमो नमः उगणाभिस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः शनिभ्यो मृगयुभ्यश्च वो नमो नमः शभ्यः सवतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च पिप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविष्टाय च नमो मीढुष्टमाय च खुमते च नमो ऋषवाय च वामनाय च नमो बृहते च वरकीयसे च नमो वृद्धाय च समृद्धे च नमो अग्न्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वष्मन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वशान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आशुकेणाय च सुरथाय च नमः शूराय च भेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च पुंडिसाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णवे खायु चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो पीतधराय च तप्ताय च नमो मेघ्याय च उदित्याय च नमो वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रीवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कूल्याय च नमः षष्ठ्याय च फेन्याय च नमः शिखत्याय च रुवाय्याय च नमः किग्गुंशलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः इरिण्याय च वृत्थ्याय च नमः व्रज्याय च गोष्ठाय च नमः स्थल्प्याय च गेय्यजाय च
जन्म हृदयाय च निवेख्याय जन्म काट्याय च गौवरेष्ठाय जन्म शुष्क्याय च हृत्याय जन्म पागुंसभ्याय च रस्याय जन्म लोप्याय चोलप्याय जन्म ऊर्व्याय च शूर्व्याय जन्म पर्णाय च पर्णसदाय जन्म उद्गुरुमाणाय च अभिघ्नते च नमः अखितते च प्रखितते च नमः खुकृद्भ्यो धनुष्कृतश्चवो नमो नमो वः किरीकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विष्णत्केभ्यो नमः निहतेभ्यः द्रापे अन्धसस्पते तरितनीललोहितो आसां प्रजानां मेघां पशूनां माभिर्मारुङ्मोचनः किञ्चना ममत इमा रुद्राय तवसे कवर्दिने क्षयद्वीराय प्रभरामहे मतेः यथा समसद्विपदे चतुपदे स्वन्पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्र शिवातनोः शिवा विश्वाहा भेखजी शिवारुद्रस्य भेखजी दयानो मृडजीवसे परिणोद्रस्य हेतृवृक्तु पृथ्वेखस्य दुर्मतिरघायोः अवस्थिता मुखद्भ्यस्तनूपमीजस्तोकायतनयाय मृड मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्षायुधन्यधाय कृतिमशानाचर पिनाकं बिभ्रदागैः विगिरिद्रविलोहिता नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेतयो न्यमस्मन्योपन्तुताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि चेरुद्राधिभूम्यां तेखांशास्त्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्रणवेन्तरिक्षे भवाधि तेखांशास्त्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठादिवगुणदापस्थिताः तेखांशास्त्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः सिद्धिकण्ठाः सर्वाधोक्षमाजराः तेखांशास्त्रयोजनेव धन्वानि तन्मसि जे वृक्षे कुशस्पिञ्जरा नीलग्रीवा विलोहिताः तेखांशास्त्रयोजनेव धन्वानि तन्मसि जे भूतानामधिपतयो विशिखाशः कवर्दिनः तेखांशास्त्रयोजनेव धन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदायुजुतः तेखांशास्त्रयोजनेव धन्वानि तन्मसि जे तीर्थानि प्रसरन्ति श्रीकास्तानि गङ्गिणः तेखांशास्त्रयोजनेव धन्वानि तन्मसि जेन्नेषु विदन्ति पात्रेषु पिबतो जनान्न तेखांशास्त्रयोजनेव धन्वानि तन्मसि जयेतावन्तश्च भूयागुंशस्य दिशो रुद्रापितस्थिरे तेखांशास्त्रयोजनेव धन्वानि तन्मसि नामोऽस्तु द्रेभ्यो जे दिवि जेखां वरेखमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशो द्विचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृटयन्तु ते जन्तिक्मोजश्च नो द्वेष्टितमेखाञ्जं भेदन्मा नमोऽस्तु द्रेभ्यो जेन्तरिक्षे जेखां वातैखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशो द्विचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृटयन्तु ते जन्तिक्मोजश्च नो द्वेष्टितमेखाञ्जं भेदन्मा नमोऽस्तु द्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचीर दशो द्विचीर दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृटयन्तु ते जन्तिक्मोजश्च नो द्वेष्टितमेखाञ्जं भेदन्मा ॐ स्वहं भुवं भू हरिः ॐ मा वयगुं सोमरते तो मनस्तनोकुब्रतः प्रजावन्तः शचीमहि एकते दुर्भागः सहस्रसाम्बिकया तं जुखसस्वाहि खते दुर्भागा खुस्ते पशुः अवरुद्रमधिमज्जवदेवं त्र्यम्बकं जथा नो वशस्कृद्धानः श्रेयस्सकृद्धानो व्यवसायात् भेगजमसि भेगजङ्गवे स्वाय पुरुखाय भेगजं सुगं मेखाय मेखे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मारुवारुकं यो बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मारुवारुकं यो बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मूजवतोतिः अवततधन्वापि नागावसः कृत्तिवासा हि वंशन्नः शिवोतिः त्यायुखं जमदग्नेः कश्यपश्यद्रायुखं जद्देवे कुद्रायुखं तन्नो असुरायुखं शिवो नामा शिवतिस्ते पिता नमस्ते अस्तु मां माहि गुंसीः निवर्तयाम्याजुखेन्नाद्याय प्रजन्नाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्ज्याय हरिः ॐ मा उग्रश्च भीमश्च ध्वान्तश्च धुनिश्च साशुवाश्चाभिगुवाच विक्षिपः स्वाहा अग्निगुं हृदयेन शनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जग्ना सर्वं मतस्नाभ्यामीशानं मन्युना महादेवन्तः पर्शव्येनोग्रं देवमनुषुना वसिष्ठः नुः सिंगिनी कोश्याभ्याम् उग्रं लोहितेन पुत्रं सौव्रतेन उदरं दौरतेनेन्द्रं प्रगटेन मरुतोवरेण साध्यान् प्रमोदा भवस्य कण्ठं दृश्यान्तः पार्श्व्यं महादेवस्य चकृत्सर्वस्य वनिष्ठुः पशुपतेः पुरी तत लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नाभ्यः स्वास्तभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृत्ये स्वाहा प्रायश्चित्ते स्वाहा भेगजाय स्वाहा जमाय स्वाहा हन्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मात्याये स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावापृथिव्यां स्वाहा हरिः ॐ मा वाजसमये प्रसवसमये प्रयतिसमये प्रसिद्धिसमये धीतिसमये क्रतुसमये स्वरसमये श्लोकसमये श्रवसमये स्तुतिसमये ज्योतिषसमये स्वच्चमये जज्ञेन कलवन्तां प्राणसमये पानसमये व्यानसमये सुच्चमये चित्तञ्चमे आधीतञ्चमे वाक्चमे मनस्समये चक्षुसमये श्रोत्रञ्चमे दक्षचमे बलञ्चमे जज्ञेन कलवन्तां ओजस्समये सहस्रचमे आत्माचमे तनुश्चमे शर्मचमे वर्मचमे ङाञ्चमे स्थिनिचमे परोङ्गुंचमे शरीराणि च आयुष्चमे जलाचमे जज्ञेन कलवन्तां ज्येष्ठञ्चमे आधिपत्यञ्चमे मन्युश्चमे भामश्चमे मत्समे भस्समे जयमाचमे महिमाचमे वरिमाचमे प्रतिमाचमे वरिखिमाचमे द्राघिमाचमे वृद्धञ्चमे वृद्धिश्चमे
जज्ञेन कुर्वन्तां सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिख्यमाणञ्च मे सूक्तञ्च मे सुकृत्यञ्च मे जज्ञेन कुर्वन्तां ऋतञ्च मे मृतञ्च मे यक्षमञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमितरञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुधिरञ्च मे जज्ञेन कुर्वन्तां जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे शूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च मे जज्ञेन कुर्वन्तां सञ्च मे मयश्च मे प्रियञ्च मे नुगामश्च मे कामश्च मे शौपनश्च मे भगच्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वशीयश्च मे सच्च मे जज्ञेन कुर्वन्तां ऊर्गच मे सोदरताच मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे शक्तिश्च मे सवीतिश्च मे कृषिश्च मे वृषश्च मे जैत्रञ्च मोद्विद्यञ्च मे जज्ञेन कुर्वन्तां रहिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुश्च मे प्रभुश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे शिदञ्च मे नञ्च मे शुच्च मे जज्ञेन कुर्वन्तां वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविखच्च मे सुगञ्च मे सुपथ्यञ्च मे रिद्धञ्च मे रिद्धिश्च मे कृतञ्च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जज्ञेन कुर्वन्तां व्रीहश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गोश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्ञेन कुर्वन्तां अस्माच्च मे मृत्तिकाश्च मे गिरयश्च मे प्रोताश्च मे चिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे शीशञ्च मे द्रवुच्च मे जज्ञेन कुर्वन्तां अग्निशमापश्च मे विरुधश्च मे ओखदश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे वशुवारण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जज्ञेन कुर्वन्तां वशुच मे वसतिश्च मे कर्मच मे शक्तिश्च मे अर्थश्च मे हेमश्च मे त्याज मे गतिश्च मे जज्ञेन कुर्वन्तां अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविताच मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखाच मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जज्ञेन कुर्वन्तां मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाताच मे इन्द्रश्च मे त्वष्टाच मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वेच मे देवान्द्रश्च मे जज्ञेन कुर्वन्तां पृथ्वी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समाश्च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जज्ञेन कुर्वन्तां अग्गुंश्च मे रश्मिश्च मे दाभिश्च मे धिपतिश्च मे उपागुंश्च मे अन्तर्जामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जज्ञेन कुर्वन्तां आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्नश्च मे महावैश्वदेवश्च मे ऋतुतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्ग्निवतश्च मे हार्योजनश्च मे जज्ञेन कुर्वन्तां सृजश्च मे चमशाश्च मे वायव्याञ्च मे द्रोणकलश्च मे ग्रावाणश्च मे धिगवणश्च मे पूतभृच्च मे आधवनीश्च मे वेदिश्च मे वरश्च मे वृत्श्च मे सुगाकारश्च मे जज्ञेन कुर्वन्तां अनिश्च मे घर्मश्च मे अर्घश्च मे सूर्यश्च मे प्राणश्च मे सोमेधश्च मे पृथ्वीश्च मे दितिश्च मे दितिश्च मे द्यौश्च मे अंगुलयः शक्करयोदिश्च मे जज्ञेन कुर्वन्तां रतञ्च मे तवश्च मे तवश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठी वे बृहद्रन्ध्रश्च मे जज्ञेन कुर्वन्तां एकाच मे त्रिशश्च मे त्रिशश्च मे पञ्चच मे पञ्चच मे सप्तच मे सप्तच मे नवच मे नवच मे एकादश मे एकादश मे त्रयोदश मे त्रयोदश मे पञ्चदश मे पञ्चदश मे सप्तदश मे सप्तदश मे नवदश मे नवदश मे एकविंशतिच मे एकविंशतिच मे त्रयोविंशतिच मे त्रयोविंशतिच मे पञ्चविंशतिच मे पञ्चविंशतिच मे सप्तविंशतिच मे सप्तविंशतिच मे नवविंशतिच मे नवविंशतिच मे एकत्रिंशच्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्ञेन कुर्वन्तां चतस्रश्च मे ष्टौच मे ष्टौच मे द्वादश मे द्वादश मे षोडश मे षोडश मे विंशतिच मे विंशतिच मे चतुर्विंशतिच मे चतुर्विंशतिच मे अष्टाविंशतिच मे अष्टाविंशतिच मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जज्ञेन कुर्वन्तां त्रयोविंश मे त्रयोविंश मे द्वितीयवार्ष मे द्वितीयोहिच मे पञ्चाविंश मे पञ्चाविंश मे त्रयोदश मे त्रयोदश मे त्रयोदवार्ष मे त्रयोदशहिच मे जज्ञेन कुर्वन्तां पष्ठवार्ष मे पष्ठौहिच मे ओक्षाच मे ओषाच मे रेखवच्च मे बेहच्च मे डवाच मे धेनुच मे जज्ञेन कुर्वन्तां वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वशवे स्वाहा अर्पतये स्वाहा निर्मुग्धाय स्वाहा मुग्धाय वै नगुंशिनाय स्वाहा विनगुंशिनान्त्याय स्वाहान्त्याय भवनाय स्वाहा भुवनस्पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणमित्राय जनताः जमना ऊर्जे त्वाभिषे त्वाप्रजानां त्वाधिपत्याय आयुर्जज्ञेन कुर्वन्तां प्राणो जज्ञेन कुर्वन्तां चक्षुर्जज्ञेन कुर्वन्तां श्रोत्रं जज्ञेन कुर्वन्तां वाक् जज्ञेन कुर्वन्तां मनो जज्ञेन कुर्वन्तां आत्मा जज्ञेन कुर्वन्तां ब्रह्मा जज्ञेन कुर्वन्तां ज्योतिर्जज्ञेन कुर्वन्तां गुंसत् जज्ञेन कुर्वन्तां पृष्ठं जज्ञेन कुर्वन्तां जज्ञो जज्ञेन कुर्वन्तां स्तोमश्च जौश्च ऋक्च शामश्च बृहच्च रथन्तरं च स्मृतेवा अगन्मामृता भूम प्रजापतेः प्रजाभूमवेट् स्वाहा हरिः ओम् ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानो जन्मे छिद्रं चक्षुः हृदयस्य मनसो वात्रिणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु वनिषस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया निस्त्रा भूदूती सदा वृथा सखा कया शिष्टया वृथा कस्त्वा सत्यो मदानाम् अगुंहिष्टो मत्सदन्धस दृढाजिदारुजे वशुअभि पुनः सखीनामभिताजतृणां स्तम्भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रवन्दसे बृहन्न कया स्तोत्रिभ्यः आभर इन्द्रो विश्वस्य राजति सन्नो अस्त्युपदे सञ्चतुपदे सन्नो मित्रः सम्वरुणः सन्नो भद्रजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्मः सन्नो वातः पवतां सन्नस्तपतु सूर्यः सन्नः कनिक्रदेवः पर्जन्यो अभिवरेखतु वहानि सम्भवन्तु नः सकुङ्ग्रात्रिः प्रतिह्यताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूखणा वाजसातो समिन्द्रा सोमा सुविदाय सञ्जोः सन्नो देवीरभिष्टया भुवन्तु पीतये सञ्जोरभिस्रवन्तु नः शिवना पृथिविनो भवान् अक्षरानिवेशनि गच्छानः सर्मसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्य भाजते नौषतिरिव मातरः तस्मारङ्गमामोजसाय जन्मथ आपो जन्था जनः द्योः शान्तिरन्तरिक्षं शान्तिः पृथ्वी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिरुषे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृङ्गमामत्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मामत्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृङ्गमा जोगदे सन्धिभ्यासं जोगदे सन्धिभ्यासं नमस्ते
नमस्ते हर्षे शोचिके नमस्ते अस्तुर्चिके न्यास्ते अस्मत्तपन्तु हितयः पावकवश्मं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनतनवे नमस्ते भगवन् सुतः स्वः समीहसे जतो यतः समीहसे ततो नो भयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियानापोखतयो सन्तु दुर्मत्यास्तस्मै सन्तु जोस्मान् द्वेष जञ्च वैनिघ्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमच्चरद पश्येम सरदः शतं जीवेम सरदः शतं शृणुयाम सरदः शतं बब्रवाम सरदः शतमदीनाः स्याम सरदः शतं भुज सरदः शतात् हरिः ओं मा स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयो खदिः पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओं विष्णोरनाटमसि विष्णोः स्नप्त्रयस्थो विष्णोः शूरसि विष्णो ध्रुवोसि वैष्णवसि विष्णुदित्वा ओं अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता सुधा देवता दित्या देवता मरुदो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्मां भूतभुवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविक्रणाय नमो बलविक्रणाय नमो बलाय नमो बलप्रमुखाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानो सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो यस्तु सदा शिवम् ओं शिवो नामाशिषोतिस्ते पिता नमस्ते स्वां माहि गुंसीः निवर्तयाम्याजुहेन्नाद्याय प्रजनाय राजपोखाय प्रजास्पाय सुवीर्याय ओं विश्वानि देव सवितरुदितानि परास्वजधरन् तन्नाशों द्योः शान्तिरन्तरिक्षुं शान्ति पृथ्वी शान्तिरापः शान्तिरोखदयः शान्ति वनस्पतयः शान्तिर्षे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधियं सर्वेखां वा एक वेदानागुणसोजसामा सर्वेखामेव वैनमेतद्वेदानागुणसेना विषिञ्चति ओं शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर अनेन कृतेन श्रीरुद्रीपाठकर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां नमः श्रीसाम्ब सदाशिवार्पणमस्तु षडङ्गन्यासाः हरिः ओं मम मनोज्योतिर्जुखदां माजस्य बृहस्पतिर्यमन्तरोत्तरिष्टं जज्ञगुंसमिमं दधातु विश्वे देवासह्यमादयन्ताम् ओं प्रतिष्ठौ मृत्याय नमः ओं अपोधग्निः समिधः जनानां प्रतिधेनुं विवायति मुखाशम्म जह्वा युवप्रवयामुज्जिहानाः प्रभानवः शिष्टतेनागमच्छों सरसे स्वाहा ओं मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृता जातमुनिम्म कविगुं सम्राजमतिथिञ्जनानामासन्ना पात्रञ्जनन्तदेवाः ओं शिखायेव षडों वर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनान्वस्ताम् उरोर्वरीयो वरुणस्ते कृणोत्यन्तन्त्वानुदेवा मदन्तों कवचाय ओं विश्वतक्षुरुत विश्वतो मुखो विश्वतो बाहुर्त विश्वतस्पाद सम्बाहुभ्यां धमति सम्पतते द्यावा भूमि जनयन् देवैक ओं नेत्रत्रयाय वषट् ओं मानस्तोकेतनये मानायुमानो गोखुमानो अश्वेखुरीदिख मानो वीरान्द्रभामिनो वधेरिह विखन्तः सतमितवाहवामहे ओं अस्त्राय फट् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर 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 महादेव श्रीसाम्ब सदाशिवार्पणमस्तु।